नारायणीयम् 64வது दशकम् गोविन्दपट्टाभिषेकम् आलोकशैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वाधिकस्त्वयि अनुराग ऐषाम् ऐदिष्ट तावत् बहुमानभारः ततोऽवमानोदिततत्त्वबोधः सुरादिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टवर्गः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्मां सुरभिः पयोभिः गोविन्दनामाङ्गितमप्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पातोभिरिन्द्रोऽपि च दातहर्षः जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः न केऽपि वैकुण्ठपदेभ्यलभ्यां श्रियं प्रभेदे भवदप्रभावात् कदाचिदन्तर्यमनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतु मगापुरीं त्वं तां वारुणीं कारणमत्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकन बद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्ये स्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाहप्रपूर्ण कैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करबदरवदेवं देवकृत्तावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः। गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।